कुले श्रोतुमिच्छामि पादुका भक्तिलक्षणम् आचारमपि देवेश वद मे करुणानिधे। शृणु देवी प्रवक्ष्यामि यन्मां त्वं परिपृच्छसि तस्य श्रवणमात्रेण भक्तिरासु प्रजायते। वाग्भवा मूलवलये सूत्राद्याः कवलीकृताः एवं कुलार्णवे ज्ञानं पादुकायां प्रतिष्ठितम्। कोटिकोटिमहादानात् कोटिकोटिमहाव्रतात् कोटिकोटिमहायज्ञात् परा श्रीपादुका स्मृतिः। कोटिकोटिमन्त्रजपात् कोटितीर्थावगाहनात् कोटिदेवार्चनात् देवी परा श्रीपादुका स्मृतिः। महारोगे महोत्पाते महादोषे महाभये महापदि महापापे स्मृता रक्षति पादुका। दुराचारे दुरालापे दुस्संगे दुष्प्रतिग्रहे दुराहारे च दुर्बुद्धौ स्मृता रक्षति पादुका। तेनाधीतं स्मृतं ज्ञातम् इष्टं दत्तं च पूजितं जिह्वाग्रे वर्तते यस्य सदा श्रीपादुका स्मृतिः। सकृत् श्रीपादुकां देवी यो वा जपति भक्तितः स सर्वपापरहितः प्राप्नोति परमां गतिम्। शुचिर्व्याप शुचिर्व्यापी भक्त्या स्मरति पादुकाम् अनायासेन धर्मार्थ काममोक्षान् लभेत सः। श्रीनाथश्चरणाम्भोजं यस्यां दिशि विराजते तस्यां दिशि नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये। न पादुका परो मन्त्रो न देवः श्रीगुरोः परः न हि शास्त्रात् परं ज्ञानं न पुण्यं कुलपूजनात्। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः परं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोः कृपा। गुरुमूलाः क्रियाः सर्वा लोकेऽस्मिन् कुलनायिके तस्मात् सेव्यो गुरुर्नित्यं सिद्ध्यर्थं भक्तिसंयुतैः। इति कुलार्णवतन्त्रे द्वादशोल्लासे ईश्वरपार्वतीसंवादे श्रीगुरुपादुका माहात्म्यस्तोत्रम्।